श्रीरामानुजाष्टोत्तरशतनामस्तोत्रम्। रामानुजः पुष्कराक्षो यतीन्द्रः करुणाकरः कान्तिमत्यात्मजः श्रीमान् लीलामानुषविग्रहः सर्वशास्त्रार्थतत्त्वज्ञः सर्वज्ञः सज्जनप्रियः नारायणकृपापात्रम् श्रीभूतपुरनायकः अनघो भक्तमन्दारः केशवानन्दवर्धनः काञ्चीपूर्णः प्रियकरः प्रणतार्तिविनाशनः पुण्यसङ्कीर्तनः पुण्यो ब्रह्मराक्षसमोचकः यादवापादिता पार्थवृक्षच्छेतकुठारकः अनघो लक्ष्मणमुनिः शारदाशोकनाशनः निरन्तरजनाज्ञाननिर्मोचनविचक्षणः वेदान्तद्वयसारज्ञो वरदायाम्बुदायकः परेङ्गितज्ञो नीतिज्ञो यामुनाङ्गुलिमोचकः देवराजकृपालब्धषट्वाक्यार्थमहोदधिः पूर्णार्यलब्धसन्मन्त्रः शौरिपादाब्जषट्पदः त्रिदण्डधारी ब्रह्मज्ञो ब्रह्मध्यानपरायणः रङ्गेशकैङ्कर्यरतो विभूतिद्वयनायकः गोष्ठीपूर्णकृपालब्धमन्त्रराजप्रकाशकः वररङ्गानुकम्पात्तद्राविडाम्नायपारगः मालाधरार्यसुज्ञातद्राविडाम्नाय तत्त्वधीः चतुःसप्ततिशिष्याड्यः पञ्चाचार्यसमाश्रयः प्रपीतविशतीर्थाम्बः प्रकटीकृतवैभवः प्रणतार्तिहराचार्यदत्तभिक्षैकभोजनः पवित्रीकृतकूरेशो भागिनेयत्रिदण्डकः कूरेशदाशरथ्यादिचरमार्थप्रदायकः रङ्गेशवेङ्कटेशादिप्रकटीकृतवैभवः देवराजार्चनरतो मूकमुक्तिप्रदायकः यज्ञमूर्तिप्रतिष्ठाता मन्नाथो धरणीधरः वरदाचार्यसद्भक्तो यज्ञेशार्तिविनाशकः अनन्ताभीष्टफलदो विठ्ठलेन्द्रप्रपूजितः श्रीशैलपूर्णकरुणालब्धरामायणार्थकः प्रपत्तिधर्मैकरतो गोविन्दार्यप्रियानुजः व्याससूत्रार्थतत्त्वज्ञो बोधायनमतानुगः श्रीभाष्यातिमहाग्रन्थकारकः कलिनाशनः अद्वैतमदविच्छेत्ता विशिष्टाद्वैतपारगः कुरङ्गनगरी पूर्णमन्त्ररत्नोपदेशकः विनाशिताखिलमतशेषीकृतरमापतिः पुत्रीकृतशठारातिषटजित्सूक्तिवर्धनः
भाषा दत्तः यग्रीवो भाष्यकारो महायशाः। पवित्रीकृत भूभागः कूर्मनाथ प्रकाशकः। श्रीवेङ्कटाचलाधीश शङ्खचक्रप्रदायकः। समीचीनार्य सच्छिष्य सत्कृतो वैष्णवप्रियः। कृमिकण्ठनृपध्वंसी सर्वमन्त्रमहोदधिः। अङ्गीकृतान्ध्रपूर्णाख्यः सालग्रामप्रतिष्ठितः। श्रीभक्तग्रामपूर्णेशो विष्णुवर्धनरक्षकः। बौद्धद्वान्ध्रसहस्रांशुशेषरूपप्रदर्शकः। नगरीकृतवेदाद्रिः दिल्लीश्वरसमर्चितः। नारायण प्रतिष्ठाता संपत्पुत्र विमोचकः। सनत्कुमार जनक साधुलोक शिखामणिः। सुप्रतिष्ठित गोविंदराजः पूर्णमनोरथः। गोदाग्रजो दिग्विजेता गोदाभीष्ट प्रपूरकः। सर्वसंशय विच्छेत्ता विष्णुलोक प्रदायकः। अव्याहत महद्वर्त्मा यति राजो जगद्गुरुः। एवं रामानुजार्यस्य नाम्नामष्टोत्तरं शतम्। यः पठेत् शृणुयाद्वापि सर्वान् कामानवाप्नुयात्। यदान्ध्रपूर्णेन महात्मनेदम् कृतं स्तुतं सर्वजनावनाय। तज्जीवभूतं भुवि वैष्णवानां बभूव रामानुजमानसानां।